नमाम्यहम् अगस्त्यमुनि संक्रांत नाना वैद्यधुरंधरम् भवद्भं सच्चिदानन्दं सद्गुरुं तं नमाम्यहम् वाद्योदच्यदिव्यनाम सङ्कीर्तनकलाच्चिदानन्दं सद्गुरुं तं नमाम्यहम् दत्तपीठाधिपं धर्मरक्षणोपायबन्धुरम् सत्त्वं सच्चिदानन्दं सद्गुरुं तं नमाम्यहम् विभूतभक्तसम्मोहमवधूतं जगद्गुरुम् स्वाश्रयं सच्चिदानन्दं सद्गुरुं तं नमाम्यहम् साधुत्वं भक्तिमैश्वर्यं दानं योगमरोगताम् धर्मविज्ञानमानन्दं सद्गुरुस्तवतो लभेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ सरस्वती श्रीगुरुसच्चिदानन्दं सद्गुरुं तं नमाम्यहम् दत्तपीठाधिपं धर्मरक्षणोपायबन्धुरम् सत्त्वं सच्चिदानन्दं सद्गुरुं तं नमाम्यहम् विभूतभक्तसम्मोहमवधूतं जगद्गुरुम् स्वाश्रयं सच्चिदानन्दं सद्गुरुं तं नमाम्यहम् साधुत्वं भक्तिमैश्वर्यं दानं योगमरोगताम् धर्मविज्ञानमानन्दं सद्गुरुस्तवतो लभेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ सरस्वती